श्री गणेशाय नमः। अथ श्री शिव विष्णु स्तोत्र। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः, विज्ञानघन एवास्मि शिवोऽस्मि किमतः परम्। न निजं निजवद्भाति अन्तःकरणजृम्भणात्, अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः। संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परम्। व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णोश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे, यथान्तरं न पश्यामि तेन तौ दिशतः शिवम्। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे, शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदाः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्, यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण कवचम्। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं, रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादिश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः। त्रिष्टुप्छन्दः लक्ष्मीनारायणदेवता। श्रीं बीजं ह्रीं शक्तिः। ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्सौः नेत्रीवताल्लक्ष्मी
गोविन्दो जगतां पतिः ह्रीम्नाशां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः श्रीमुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः आं ईं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मीनृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मीकैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मीजगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मीचतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मीगदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मीसहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः शङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः ह्सौः ह्सौः वहनिर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः
स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं शुधिः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सावधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्री चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यौषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः श्रीशिव लक्ष्मीनारायण चन्द्रदेवार्पणमस्तु। अथ श्री शिवविष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परम् न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परम् व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय
विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदाः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण कवचम्। श्रीभैरव उवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः लक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः ह्सौः नेत्रीवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः आं ईं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः ह्रीं ह्रीं ऐं पातु पृष्ठं ह्सौः लक्ष्मीनृसिंहकः ॐ अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः कं खं गं घं गुदं पातु
श्रीं लक्ष्मीकैटभान्तकः चं छं जं झं पातु शिस्नं लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मीसहस्रपात् अङं यम् अणं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः शङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः हा ह्सौः ह्सौः वहनिर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना
साबधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। अथ श्री चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यौषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्रीशिव लक्ष्मीनारायण चन्द्रदेवार्पणमस्तु। अथ श्री शिवविष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परम् न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परम् व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदाः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण कवचम्। श्रीभैरव उवाच
अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः लक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः ह्सौः नेत्रीवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु
यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः शङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः हा ह्सौः ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी
लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। अथ श्री चन्द्रमस्तोत्रम्। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः पोषयन्त्यौषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्रीशिव लक्ष्मीनारायण चन्द्रदेवार्पणमस्तु। अथ श्री शिवविष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परम्। न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परम्। व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदाः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण कवचम्। श्रीभैरव उवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः।
यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादिश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। दृष्टोऽच्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः दृष्टोच्छन्दः लक्ष्मीनारायणदेवता। श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। ह्सौः नेत्रीवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः। नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। आं ईं ईं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः। ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मीगरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मीनृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मीकैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मीजगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मीचतुर्भुजः। यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मीगदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मीसहस्रपात्। अङं यं अणं नं मं मे पातु लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादौ नरसिंहकः। शङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः।
अनिरुद्धः सर्वकालं विश्वक्षेणश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः हा ह्सौः ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना साबधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्री चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यौषधीवनं
सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः। श्रीशिव लक्ष्मीनारायण चन्द्रदेवार्पणमस्तु। अथ श्री शिव विष्णु स्तोत्र। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदाः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण कवचम्। श्रीभैरव उवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। तृष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः तृष्टुप्छन्दः लक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं
लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्सौः नेत्रीवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात्सायं निषादौ नरसिंहकः। शङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः हा ह्सौः ह्सौः वहनिर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं
सर्वसारस्वतप्रदां लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना साबधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्री चन्द्रमस्तोत्रम् ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणः पोषयन्त्यौषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुं मुहुर्मुहुः श्रीशिव लक्ष्मीनारायण चन्द्रदेवार्पणमस्तु।